देवीः तस्य ते पावितरपते पावितरपो तस्य जतकामः बोले तज्जगेयम् श्रीराजनम्य ॐ केशवाय नमः ॐ नारायणाय नमः ॐ माधवाय नमः ॐ गोविन्दाय नमः हस्तं प्रक्षाल्य भूमिं प्रार्थयेत् ॐ पृथिवी त्वया धृता लोकात् देवी त्वं विष्णुना धृता त्वं च धारय मां देवी पवित्रं कुरु चासनम् आधारशक्तिकमलाशनायै नमः सकलोपचारार्थे गन्धाक्षतपुष्पाणिं समर्पयामि शिखाबन्धनम् ॐ मानस्तोते तनये मान आयोगे मानो गोमानो अशवे घोरे रेताः मानो वीरान्द्रुदरभामेनो वधीराधिकमन्दः सदमितवाहवामहे अथ प्राणायां कुर्युः